ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीकृष्णाय परमात्मने नमः। ॐ श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता। श्रीमद्भगवद्गीता। अथ अथ तृतीयोऽध्यायः। तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। अथ तृतीयोऽध्यायः। कर्मयोगः। कर्मयोगः। Now this is chapter 3, verse 28, 28th verse. We will practice now. Please repeat after me 3 times. Tattvavittu. तत्त्ववित्तु तत्त्ववित्तु तत्त्ववित्तु। Mahabaho. महाबाहो। Tattvavittu Mahabaho. तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। You can be little slower, okay? Because others should also learn, right? Tattvavittu Mahabaho. तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। तत्त्ववित्तु महाबाहो। Gunakarma. गुणकर्म। विभागयोः। विभागयोः। गुणकर्म। गुणकर्म। विभागयोः। विभागयोः। गुणकर्म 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 विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। 3 times. तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु विभागयोः। विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो। See, wait. विभागयोः। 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 Okay. तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। तत्त्ववित्तु विभागयोः। विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः। विभागयोः। Okay, with practice we'll get. गुणा। गुणा। गुणेषु वर्तन्ते। गुणेषु वर्तन्ते। गुणा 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 गुणेषु वर्तन्ते। इति मत्वा न। इति मत्वा न। सज्जते। सज्जते। इति मत्वा। इति मत्वा न। इति मत्वा न सज्जते। इति मत्वा न सज्जते। इति मत्वा न सज्जते। इति मत्वा न सज्जते। गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते। गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा इति मत्वा न सज्जते। इति मत्वा न सज्जते। Very good. I will say, you repeat 3 times. Okay. तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म I'm not getting it. गुणकर्म विभागयोः। गुणकर्म विभागयोः। Correct. Okay. गुणकर्म विभागयोः. 3 times you tell this. गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः। गुणकर्म विभागयोः। गुणकर्म विभागयोः गुणकर्म विभागयोः गुणकर्म विभागयोः। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते। Very good. Okay. Om Hari Om Tat Sat.